माधवाय नमः गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः रामाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अधोक्षराय नमः नारसिंहाय नमः हरये नमः श्रीकृष्णाय नमः दैवी गायत्री छंदः प्राणायामे विनियोगः ओं भूः ओं भुवः ओं स्वः ओं महः ओं जनः ओं तपः ओं सत्यं प्रचोदयाते श्रेष्ठमानकल्पे वैवस्वतमनन्तरे कलियुगे प्रथमकाले जम्बूद्वीपे भारतवर्षे भरतखण्डे वेदोदक्षिणदिग्भागे श्रीदेवस्य नैऋत्यप्रदेशे कृष्णाकावेर्योः मध्यप्रदेशे कौणेश्वरदेव्याः आलये अलङ्कारमण्डपे अस्मिन् वर्तमानेन व्यवहारिकान्तराणेन प्रभवान् कृष्णात्